20th दशकं प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेघ्रराजात् उदितो हि नाभिः त्वां दृष्टवान् इष्टदम् इष्टिमध्ये तवैव तुष्टे कृतयज्ञकर्मा अभिष्टुः तत्र मुनीश्वरैः त्वं राज्ञः स्वतुल्यं सुतम् अध्यमानः स्वयं जनिष्ये अहम् इति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्यां त्वम् अंशदो भूः ऋषभाभिधानः अलोकसामान्य गुणप्रभाव प्रभाविदाशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवल्निषेवी गतः किलानन्दपदं पदं ते इन्द्रः त्वत् उत्कर्ष कृतात् अमर्षात् भवर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षं एनद् व्यदधाः सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीं अथोद्वहन् आत्मरथाशयोऽपि अजीजनत् तत्र शतं तनूजा येषां क्षितीशो भरतो अग्रजन्मा न वा भवन् योगिवरानवान्ये त्वपालय भारतवर्षखण्डान् सैका त्वशीतिः तव शेषपुत्राः तपोबलात् भूसुर भूयमेयुः उक्त्वा सुतेभ्यो अथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वित मुक्तिमार्गान् स्वयं गतः पारमहंसवृत्तिम् अधा जडोन्मत्त पिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्यां चिरं चरल्लाप्य परं स्वरूपं तवा हृदाङ्गः कुटकाचले त्वं तापान् ममापाकुरु वादनाथ 21st दशकं मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रधान वनिताजनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकम् अधीश्वर संशये त्वां भद्राश्रव नामक इलावृतपूर्ववर्षे भद्रश्रवोभिः ऋषिभिः परिणूयमानं कल्पान्त गूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि
दक्षिणगते हरिवर्षवर्षेः प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध ज्ञानप्रदं नरहरिं भगवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमालेः लीला विशेष ललितस्मित शोभनाङ्गं लक्ष्म्या प्रजापति सुतैश्च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये अपि उदीचि खलु रम्यकनामवर्षेः तद्वर्षनाथ मनुवर्य सपर्यमाणं भक्तैकवत्सलम् अमत्सर हृत्सुभाल्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मय समाह्वयम् औत्तराहम् आसीनम् अद्रिधृति कर्मठः कामठाङ्गं संसेविते पितृगण प्रवरो अर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मा किञ्चोत्तरेषु कुरुषु प्रिययाधरण्याः संसेवितो महित मन्त्रनुतिप्रभेदैः दंष्ट्राक्र घृष्टघनपृष्ठ गरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षेः संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुत रूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं सांख्ययोगनुतुभिः समुपास्यमानः आकल्पकालम् इह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमा प्लाक्षे अर्करूपम् आयिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनि वह्निरूपं क्रौञ्चे अम्बुरूपम् अथ वायुमयं च शाके त्वां ब्रह्मरूपम् अयि पुष्करनाम्नि लोकाः सर्वैः ध्रुवादिभिः उडुप्रकरैः गृहैश्च पुच्छादिकेषु अवयवेषु अभिकल्प्यमानैः त्वं शुंशुमारवपुषा महताम् उपास्यः सन्ध्यासु रुन्धिनरकं मम सिन्धुशाय पातालमूल भुविशेषतनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः चुष्टं भजे हरगतान् गुरुगेहनाथ।